क्षुल्लगेभ्यश्च च वः वो नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथेभ्यः रथेभ्यश्च च वः वो नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथवदिभ्यः रथवदिभ्यश्च रथवदिभ्य इति रथवदेभ्यः च वः वो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानिभ्यः च वः वो नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहीतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च सङ्ग्रहीतृभ्य इति सङ्ग्रहीतृभ्यः च वः वो नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्य इति दक्षाभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः च वः वो नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च च वः वो नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च च वः वो नमः नमो नमः नम इषुकृद्भ्यः इषुकृद्भ्यो धन्वकृद्भ्यः इषुकृद्भ्य इति इषुकृतोभ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य